पश्यामि देवांस्तव देव देहे सर्वांस्तथा भूतविशेषसङ्घान् ब्रंहाणमीशं कमलासनस्थं ऋषींश्च सर्वानुरगांश्च दिव्यान् अनेकबाहूदरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपं सर्वतो न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वरा विश्वरूप किरीटिनं गदिनं चक्रिणं च तेजो राशिं सर्वतो दीप्तिमन्तं पस्यामित्वां दुर्निरीक्ष्यं समन्तात् दीप्तानलार्कद्युतिमप्रमेयम् अनादिमध्यान्तमनन्तवीर्यम् तेजो राशिं सर्वतो दीप्तिमन्तं दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा धृतिं न विन्दामि शमं च विष्णो अनादिमध्यान्तमनन्तवीर्यम् अनन्तबाहुं अनन्त शशिसूर्यनेत्रम् अस्यामित्वाम् त्वाम् स्वतेजसा विश्वमिदं तपन्तम्